नमस्सर्वेभ्यः सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे दशरूपकविधानं नाम 18 अध्यायं शृणुमः। वर्तयिष्यामहं विप्रा दशरूपविकल्पनं नामतः कर्मतश्चैव तथा चैव प्रयोगतः नाटकं सप्रकरणं मङ्गोव्यायोग एव च भाणः समवकारश्च वीथिप्रहसनं दिमः ईहामृगश्च विज्ञेयो दशमो नाट्यलक्षणे एतेषां लक्षणमहं व्याख्यास्याम्यानुपूर्वशः सर्वेषामेव काव्यानां मातृकावृत्तयः स्मृताः आभ्यो विनिसृतं ह्येतत् दशरूपं प्रयोगतः जातिभिः श्रुतिभिश्चैव स्वराग्रामत्वमागताः यथा तथा वृत्तिभेदैः काव्यबन्धा भवन्ति ग्रामौ पूर्णस्वरौ द्वौ तु यथा वैषड्जमध्यमौ सर्ववृत्तिविनिष्पन्नौ काव्यबन्धौ तथा त्विमौ ज्ञेयं प्रकरणं चैव तथा नाटकमेव च सर्ववृत्तिविनिष्पन्नं नानाबन्धसमाश्रयं वीथिसमवकारश्च तथेहामृग एव च उत्सृष्टिकाङ्गो व्यायोगो भाणः प्रहसनं दिमः कैशिकी वृत्तिहीनानि रूपाण्येतानि कारयेत् अत ऊर्ध्वं प्रवक्ष्यामि काव्यबन्धविकल्पनं प्रख्यातवस्तुविषयं प्रख्यातोदात्तनायकं चैव राजर्षिवंश्यचरितं तथैव दिव्याश्रयोपेतं नानाविभूतिभिर्युतं ऋद्धिविलासादिभिर्गुणैश्चैव अङ्गप्रवेशकाढ्यं भवति हि तन्नाटकं नाम नृपतीनां यच्चरितं नानारसभावचेष्टितं बहुधा सुखदुःखोत्पत्तिकृतं भवति हि तन्नाटकं नाम अस्यावस्थोपेतं कार्यं प्रसमीक्ष्य बिन्दुविस्तारात् कर्तव्योऽङ्गः सोऽपितु गुणान्वितं नाट्यतत्त्वज्ञैः अङ्ग इति रूढिशब्दो भावैश्च रसैश्च रोहयत्यर्थान् नानाविधानयुक्तो यस्मात् तस्मात् भवेदङ्गः अङ्गसमाप्तिः कार्या काव्यच्छेदेन बीजसंहारः वस्तुव्यापी बिन्दुः काव्यसमुद्धोऽत्र नित्यं स्यात् यत्रार्थस्य समाप्तिर्यत्र च बीजस्य भवति संहारः किञ्चिदवलग्नबिन्दुः सोऽङ्ग इति सदावगन्तव्यः ये नायका निगदितास्तेषां प्रत्यक्षचरितसम्भोगः नानावस्थोपेतः कार्यस्त्वङ्गो अवकृष्टस्तु नायकदेवी गुरुजनपुरोहितामात्यसार्थवाहानां नैकरसान्दरविहितो ह्यङ्ग इति स वेदितव्यस्तु पञ्चावरादशपरा ह्यङ्गास्युर्नाटके प्रकरणे च निष्क्रामः सर्वेषां यस्मिन्नङ्गः स विज्ञेयः क्रोधप्रसादशोकाशाभोत्सर्गोऽथ विद्रवोद्वाहौ अद्भुतसम्भवदर्शनमङ्गे प्रत्यक्षजानि स्युः एकदिवसप्रवृत्तं कार्यस्त्वङ्गोऽर्थबीजमधिकृत्य आवश्यककार्याणामविरोधेन प्रयोगेषु एकाङ्गेन कदाचित् बहूनि कार्याणि योजयेत् धीमान्
आवश्यकाविरोधेन तत्र कार्याणि रङ्गं तु ये प्रविष्टा सर्वेषां भवति तत्र निष्क्रामः बीजार्थयुक्तियुक्तं कृत्वा कार्यं यथार्थरसं ज्ञात्वा दिवसावस्थां क्षणयाममुहूर्तलक्षणोपेतां विभजेत् सर्वमशेषं पृथक् पृथक् कार्यमङ्गेषु दिवसावसानकार्यं यद्यङ्गेनोपपद्यते सर्वम् अङ्गच्छेदं कृत्वा विधातव्यम् विप्रकृष्टं तु यो देशं गच्छेत् कार्यवशानुगः अङ्गच्छेदेध संक्षेपात् निर्दिशेत्तं प्रवेशकैः सन्निहितनायकोऽङ्गः कर्तव्यो नाटके प्रकरणे च परिजनकथानुबन्धः प्रवेशकश्चापि कर्तव्यः प्रकरणनाटकविषये पञ्चाद्यादशपरा भवन्त्यङ्गाः अङ्गान्तरसन्धिषु च प्रवेशकास्तेषु तावन्तः अनयोरन्तरविहितः प्रवेशकूर्थक्रियां समभिवीक्ष्य संक्षेपार्थः सन्धिष्वर्थानां सन्निधातव्यः अङ्गच्छेदं कृत्वा मासकृतं वर्षसञ्चितं वापि तत्सर्वं कर्तव्यं वर्षादूर्ध्वं न तु काचित् यः कश्चित् कार्यवशात् गच्छति पुरुषः प्रकृष्टमध्वानं तत्राप्यङ्गच्छेदः कर्तव्यः पूर्ववत्तज्ञैः अङ्गान्तरानुसारी संक्षेपं समधिकृत्य सन्धीनां प्रकरणनाटकविषये प्रवेशकः संविधातव्यः नोत्तममध्यमपुरुषैः आचरितो नाप्युदात्तवचनकृतः प्राकृतभाषाचारः प्रयोगमाश्रित्य कर्तव्यः कालोद्धानगतिरसौ व्याख्यासारम्भकार्यविषयाणाम् अर्थाभिधानयुक्तः प्रवेशकः स्यादनेकार्थः बह्वाश्रयमपि कार्यं प्रवेशकैः संक्षिपेच्च सन्धिषु वा बहुचूर्णपदैर्युक्तं जनयति खेदं प्रयोगस्य यत्रार्थस्य समाप्तिर्न भवत्यङ्गे प्रयोगबाहुल्यात् वृत्तान्तस्वल्पकथैः प्रवेशकैः सोऽभिधातव्यः युद्धं राज्यभ्रंशो मरणं नगरोपरोधनं चैव प्रत्यक्षाणि तु नाङ्गे प्रवेशकैः संविधेयानि अङ्गे प्रवेशके वा प्रकरणमाश्रित्य नाटके वापि नवधः कर्तव्यः स्यात् यस्तत्र तु नायकः ख्यातः अपसरणमेव कार्यं सन्धर्वाग्रहणमेव वा नित्यं तैस्तैः कार्यविशेषैः प्रवेशकैः सूचयेच्चैव मध्यमपात्रे कार्यो नित्यं विष्कम्भकस्तु विज्ञेयः संस्कृतवचनानुगतः संक्षिप्तार्थः प्रवेशकवत् शुद्धः सङ्कीर्णो वा द्विविधः खलु नाटके प्रयोगज्ञैः मध्यमपात्रे शुद्धः सङ्कीर्णो नीचमध्यकृतः अङ्गान्तरे मुखे वा प्रकरणमाश्रित्य नाटके वापि विष्कम्भकस्तु नियतः कर्तव्यो मध्यमैरथमैः न महाजनपरिवारं कर्तव्यं नाटकं प्रकरणं वा ये तत्र कार्यपुरुषाश्चत्वारः पञ्च वा ते स्युः काव्यं गोपुच्छाग्रं कर्तव्यं कार्यबन्धमासाद्य ये चोदात्ता भावास्ते सर्वे पृष्ठतः कार्याः
सर्वेषां काव्यानां नानारसभावयुक्तियुक्तानां निर्वहणे कर्तव्यो नित्यं हि रसोद्भुतस्तज्ञैः। नाटकलक्षणमेतन्मया समासेन कीर्तितं विधिवत् प्रकरणमतः परमहं लक्षणयुक्त्या प्रवक्ष्यामि। यत्र कविरात्मशक्त्या वस्तुशरीरं च नायकं चैव औत्पत्तिकं प्रकुरुते प्रकरणमिति तद्बुधैर्ज्ञेयम्। यदनार्षमथाहार्यं काव्यात् प्रकरोत्यभूतगुणयुक्तम् उत्पन्नबीजवस्तु प्रकरणमिति तदभिविज्ञेयम्। यन्नाटके मयोक्तं वस्तुशरीरं च वृत्तिभेदाश्च तत्प्रकरणेऽपि योज्यं सलक्षणं सर्वसन्धिषु तु। विप्रवणिक्सजीवानां पुरोहितामात्यसार्थवाहानां चरितं यन्नेकविधं ज्ञेयं तत्प्रकरणं नाम। नोदात्तनायककृतं न दिव्यचरितं न राजसंभोगं बाह्यजनसंप्रयोगं तज्ज्ञेयं प्रकरणं तज्ज्ञैः। दासविडश्रेष्ठियुतं वेषस्त्र्युपचारकारणोपेतं मन्दकुलस्त्रीचरितं काव्यं कार्यं प्रकरणे तु। सचिवश्रेष्ठिब्राह्मण पुरोहितामात्यसार्थवाहानां गृहवार्ता यत्र भवेन्न तत्र वेश्याङ्गनाकार्या। यदि वेशयुवतियुक्तं न कुलस्त्रीसङ्गमो भवेत् तत्र अध कुलजनप्रयुक्तं न वेशयुवतिर्भवेत् तत्र। यदि वा कारणयुक्त्या वेशकुलस्त्रीकृतोपचारः स्यात् अविकृतभाषाचारं तत्र तु पाठ्यं प्रयोक्तव्यम्। अनयोश्च बन्धयोगादन्यो भेदः प्रयोक्तृभिः कार्यः प्रख्यातस्त्वितरो वा नाटकयोगे प्रकरणे च। प्रकरणनाटकभेदादुत्पाद्यं वस्तु नायको नृपतिः अन्तःपुरः सङ्गीतककन्यामधिकृत्य कर्तव्या। स्त्रीप्राया चतुरङ्गा ललिताभिनयात्मिका सुविहिताङ्गी बहुनृत्तपाठ्यगीता रतिसंभोगात्मिका चैव। राजोपचारयुक्ता प्रसादनक्रोधसंयुक्ता नायकदेवी दूती सपरिजना नाटिका ज्ञेया। प्रकरणनाटकलक्षणमुक्तं विप्रामया समासेन वक्ष्याम्यतः परमहं लक्षणयुक्त्या समवकारम्। देवासुरबीजकृतः प्रख्यातोदात्तनायकश्चैव त्र्यङ्गस्तथा त्रिकपटः त्रिविद्रवः स्यात् त्रिशृङ्गारः। 12 नायकबहुलो ह्यष्टादश नाटिका प्रमाणश्च। वक्ष्याम्यस्याङ्गविधिं यावत्यो नाटिकात् यत्र अङ्गस्तु सप्रहसनः सविद्रवः सकपटः सवीथिकः। 12 नाडीयुक्तः प्रथमः कार्यस्त्रयोपेतः कार्यस्तथा द्वितीयः समाश्रितो नाटिकाञ्चतस्रस्तु। वस्तु समापनविहितो द्विनाडिकः स्यात् तृतीयस्तु। नाडीसंज्ञा ज्ञेया मानं कालस्य यन्मुहूर्तार्थं तन्नाडिका प्रमाणं यथोक्तमङ्गेषु संयोज्यम्। अङ्गोऽङ्गस्त्वन्यार्थः कर्तव्यः काव्यबन्धमासाद्य। अर्थं हि समवकारे ह्यप्रतिसम्बन्धमिच्छन्ति। युद्धजलसम्भवो वा वायुग्निगजेन्द्रसम्भ्रमकृतो वा नगरोपरोधजो वा विज्ञेयो विद्रवस्त्रिविधः। वस्तुगतक्रमविहितो दैववशाद्वापरप्रयुक्तः
युक्तो वा सुखदुःखोत्पत्तिकृतस्त्रिविधः कपटोऽत्र विज्ञेयः त्रिविधश्चात्र विधिज्ञे पृथक् पृथक् कार्ययोगविहितार्थः शृङ्गारः कर्तव्यो धर्मे चार्थे च कामे च यस्मिन् धर्मप्रापकमात्महितं भवति साधितं बहुधा व्रतनियमतपो युक्तो ज्ञेयोऽसौ धर्मशृङ्गारः अर्थस्येच्छायोगात् बहुधा चैवार्थयोऽर्थशृङ्गारः स्त्रीसम्प्रयोगविषयेष्वर्थार्थावारदित्यत्र कन्याविलोभनकृतः प्राप्तौ स्त्रीपुंसयोस्तुरत्यर्थं निभृतं सावेगं वा यस्य भवेत् कामशृङ्गारः उष्णिगायत्र्याद्यान्यन्यानि च यानि बन्धकुटिलानि वृत्तानि समवकारि कविभिस्तानि प्रयोज्यानि एवं कार्यस्तज्ञैर्नाकारसंश्रयः समवकारः वक्ष्याम्यतः परमहं लक्षणमीहामृगस्यापि दिव्यपुरुषाश्रयकृतो दिव्यस्त्रीकारणोपगतयुद्धः सुविहितवस्तुनिबद्धो विप्रत्ययकारकश्चैव उद्धतपुरुषप्रायस्त्रीरोषग्रथितकाव्यबन्धश्च संक्षोभविद्रवकृतः सम्भेडकृतस्तथा चैव स्त्रीभेदनापहरणावमर्दनप्राप्तवस्तुशृङ्गारः ईहामृगस्तु कार्यः सुसमाहितकाव्यबन्धश्च यद्यायोगे कार्यं ये पुरुषा वृत्तया रसाश्चैव ईहामृगे विदेस्युः केवलममरस्त्रिया योगः यत्र तु वधेप्सितानां वधेप्युदग्रो भवेत्तु पुरुषाणां किञ्चित् व्याजं कृत्वा तेषां युद्धं शमयितव्यम् ईहामृगस्य लक्षणमुक्तं विप्रासमासेन डिमलक्षणं तु भूयो लक्षणं युक्त्या प्रवक्ष्यामि प्रख्यातवस्तुविषयः प्रख्यात्योदात्तनायकश्चैव षड्रसलक्षणयुक्तश्चतुरङ्गो वैडिमः कार्यः शृङ्गारः हास्यवर्जः शेषैः सर्वैरसैः समायुक्तः दीप्तरसः काव्ययोनिर्नानाभावोपसम्पन्नः निर्घातोत्कावातैरुपरागेणेन्दुसूर्ययोर्युक्तः युद्धनियुद्धाधर्षणसम्भेडकृतश्च कर्तव्यः मायेन्द्रजालबहुलो बहुपुस्तोद्धानयोगयुक्तश्च देवभुजगेन्द्रराक्षसयक्षपिशाचावकीर्णश्च षोडशनायकबहुलः सात्वत्यारभटिवृत्तिसम्पन्नः कार्योडिमः प्रयत्नानाश्रयभावसम्पन्नः डिमलक्षणमित्युक्तं मया समासेन लक्षणानुगतम् व्यायोगस्य तु लक्षणमतः परं सम्प्रवक्ष्यामि व्यायोगस्तु विधिज्ञैः कार्यः प्रख्यातनायकशरीरः अल्पस्त्रीजनयुक्तस्त्वेकाः कृतस्तथा चैव बहवश्च तत्र पुरुषा व्यायच्छन्ते यथा समवकारे न च तत्प्रमाणयुक्तः कार्यस्त्वेकाङ्ग एवायम् न च दिव्यनायककृतः कार्यो राजर्षिनायकनिबद्धः युद्धनियुद्धाधर्षणसङ्घर्षकृतश्च कर्तव्यः एवं विधस्तु कार्यो व्यायोगो दीप्तकाव्यरसयोनिः
वक्ष्याम्यतः परमहं लक्षणमुत्सृष्टिकाङ्गस्य प्रख्यातवस्तुविषयस्त्वप्रख्यातः कदाचिदेव स्यात् दिव्यपुरुषैर्वियुक्तः शेषैर्युक्तो भवेत् पुंभिः करुणरसप्रायकृतो निवृत्तयुद्धोत्थतप्रहारश्च स्त्रीपरिदेवितबहुलो निर्वेदितभाषितश्चैव नानाव्याकुलचेष्टः सात्वत्यारभटिकैशिकीहीनः कार्यः काव्यविधिज्ञे सततं ह्युत्सृष्टिकाङ्गस्तु यद्दिव्यनायककृतं काव्यं सङ्ग्रामबद्धवधयुक्तं तद्भारते तु वर्षे कर्तव्यं काव्यबन्धेषु कस्मात् भारतमिष्टं वर्षेष्वन्येषु देवविहितेषु हृद्या सर्वा भूमिः शुभगन्ता काञ्चनीयस्मात् उपवनगमनक्रीडाविहारनारीरतिप्रमोदा स्युः तेषु हि वर्षेषु सदा न भवति दुःखं न वा शोकः ये तेषामधिवासाः पुराणवादेषु पर्वताः प्रोक्ताः सम्भोगस्तेषु भवेत् कर्मारम्भो भवेदस्मिन् अङ्गस्य लक्षणमिदं व्याख्यातम् अशेषयोगमात्रगतं प्रहसनमतः परमहंसलक्षणं सम्प्रवक्ष्यामि प्रहसनमपि विज्ञेयं द्विविधं शुद्धं तथा च सङ्कीर्णं वक्ष्यामि तयोर्युक्त्या पृथक् पृथक् लक्षणविशेषं भगवत्तापसविप्रैरसैन्यैरपि हास्यवादसम्बद्धं कापुरुषसम्प्रयुक्तं परिहासाभाषणप्रायम् अविकृतभाषाचारं विशेषभावोपपन्नचरितपदं नियतगतिवस्तुविषयं शुद्धं ज्ञेयं प्रहसनं तु वेश्याचेडनपुंसकविडधूर्ताबन्धकी च यत्र स्युः अनिभृतवेषपरिच्यतचेष्टितकरणैस्तु सङ्कीर्णं लोगोपचारयुक्ता या वार्ता यश्च दम्भसंयोगः सप्रहसने प्रयोज्यो धूर्तविवादसम्पन्नः विध्यङ्गैः संयुक्तं कर्तव्यं प्रहसनं यथायोगं भाणस्यापि तु लक्षणमतः परं सम्प्रवक्ष्यामि आत्मानुभूतशंसी परसंश्रयवर्णनाविशेषस्तु विविधाश्रयो हि भानो विज्ञेयस्त्वेकहार्यश्च परवचनमात्मसंस्थं प्रतिवचनैरुत्तरोत्तरग्रथितैः आकाशपुरुषकथितैरङ्गविकारैरभिनयैश्च धूर्तविडसम्प्रयोज्यो नानावस्थान्तरात्मकश्चैव एकाङ्को बहुचेष्टः सततं कार्यो बुधैर्भाणः भाणस्याभिः निखिलं लक्षणमुक्तं तथागमानुगतं वीथ्यासं प्रति निखिलं कथयामि यथाक्रमं विप्राः वीथी स्यादेकाङ्गा तथैकहार्या द्विहार्या वा अथमोत्तममध्याभियुक्ता स्यात् प्रकृतिभिस्तिस्रभिः सर्वरसलक्षणाढ्या युक्ता ह्यङ्गैस्त्रयोदशभिः उत्खाद्यकावलगितावस्पन्दितनाल्यसत्प्रलापाश्च वाक्यैल्यधप्रपञ्चो मृदवाधिबलेच्छलं त्रिगतं व्याहारो गण्डश्च त्रयोदशाङ्गान्युत्
उदाहृतान्यस्याः अङ्गानां वक्ष्येऽहं लक्षणमधुना यथोद्देशं पदानि त्वगतार्थानि तदर्थगतये नराः योजयन्ति पदैरन्यैस्तदुत्खात्यगमुच्यते यत्रानुस्मिन् समावेश्य कार्यमन्यात् प्रसाध्यते तच्चावलगितं नाम विज्ञेयं नाट्ययोक्तृभिः आक्षिप्तीर्थे तु कस्मिंश्चित् शुभाशुभसमुत्थिते कौशलादुच्यतेऽन्योऽर्थस्तदवस्पन्दितं भवेत् हास्येनोपगतार्था प्रहेलिका नालिकेति विज्ञेया मूर्ख च सन्निकर्षे हितमपि यत्र प्रभाषते विद्वान् न च गृह्यतेऽस्य वचनं विज्ञेयोऽसावसत्प्रलापस्तु एकद्विप्रतिवचना वाक्येली स्यात् प्रयोगेऽस्मिन् यदसद्भूतं वचनं संस्तवयुक्तं द्वयोः परस्परतः एकस्य चार्थहेतोः सहास्य जननः प्रपञ्चः स्यात् यत्कारणात् गुणानां दोषीकरणं विवादकृतं दोषगुणीकरणं वा तन्मृदवं नाम विज्ञेयम् परवचनमात्मनश्चोत्तरोत्तरसमुद्भवं द्वयोच्यत्तु अन्योन्यार्थविशेषगमधिबलमिति तद्बुद्धिर्ज्ञेयम् अन्यार्थमेव वाक्यं चलमभिसन्धानहास्यरोषकरं श्रुतिसारूप्याद्यास्मिन् बहवोऽर्था युक्तिभिर्नियुज्यन्ते यद्हास्यमहास्यं वा तत्त्रिगतं नाम विज्ञेयम् प्रत्यक्षवृत्तिरुक्तो व्याहारो हास्यलेशार्थः संरम्भसम्भ्रमयुतं विवादयुक्तं तथापवादकृतं बहुवचनाक्षेपकृतं गण्डं प्रवदन्ति तत्त्वज्ञाः एतान्यङ्गानि यत्र स्युः स्पष्टार्थानि त्रयोदश तथागमसमुद्दिष्टे युक्ता प्रकृतिभिस्तथा रसेर्भावैश्च निखिलैर्युक्ता वीथि प्रकीर्तिता एकहार्या द्विहार्या वा कर्तव्या कविभिः सदा अन्यानि च लास्यविधा पङ्गानि तु नाटके प्रयुक्तानि अस्माद्विनिसृतानि तु भाण इवैकप्रयोज्यानि भाणाकृतिवल्लास्यं विज्ञेयं त्वेकपात्रहार्यश्च प्रकरणवदूह्यकार्यं संस्तवयुक्तं विविधभावं गेयपदं स्थितपाठ्यमासीनं पुष्पगण्डिका प्रच्छेदकस्त्रिमूढश्च सैन्धवाख्यं द्विमूढकम् उत्तमोत्तमकं चैव मुक्तप्रत्युक्तमेव च लास्ये दशविधं ह्येतत् अङ्गनिर्देशलक्षणम् आसनेषुपविष्टैर्यत् तन्त्रीभाण्डोपबृंहितं गायनैर्गीयते शुष्कं तद्गेयपदमुच्यते प्राकृतं यद्वियुक्ता तु पठेदात्तरसं तथा स्थिता मदनानलतप्ताङ्गी स्थितपाठ्यं तदुच्यते आसीनमास्यते यत्र चिन्ताशोकसमन्वितम् अप्रसाधितगात्रं च जिह्मदृष्टिनिरीक्षितं यत्र स्त्रीनरवेशेण ललितं संस्कृतं पठेत् सखीनां तु विनोदाय साज्ञेया पुष्पगण्डिका प्रच्छेदकः स विज्ञेयो यत्र चन्द्रातपा
हताः स्त्रियः प्रियेषु विसज्जन्ते ह्यपि विप्रियकारिषु अनिष्टुरश्लक्ष्णपदं समवृत्तेरलङ्कृतं नाट्यं पुरुषभावाढ्यं त्रिमूढकमिति स्मृतम् पात्रं बिभ्रष्टसङ्केतं सुव्यक्तकरणान्वितं प्राकृतैर्वचनैर्युक्तं विदुःसैन्धवकं बुधाः शुभार्थगीताभिनयं चतुरश्रपदक्रमं स्पष्टभावरसोपेदं व्याजचेष्टं द्विमूढकम् उत्तमोत्तमकं विद्यादनेकरसंश्रयं विचित्रे श्लोकबन्धैश्च हेलाभावविभूषितं कोपप्रसादजनितं साधिक्षेपपदाश्रयम् उक्तप्रत्युक्तमेवं स्यात् चित्रगीतार्थयोजितम् एतद्वैलास्यविधौ लक्षणमुक्तं मया तु विस्तरतः तदिहैव तु यन्नोक्तं प्रसङ्गविनिवृत्तिहेतोस्तु इति दशरूपविधानं सर्वं प्रोक्तं मया हि लक्षणतः पुररस्य शरीरगतं सन्धिविधौ लक्षणं वक्ष्ये। इति भारतीये नाट्यशास्त्रे दशरूपकविधानं नाम अष्टादशतमः अध्यायः। धन्यवादः।